समर्पयामि महाकाय कल्पान्तदानोपमा भैरवाय वस्तुभ्यं मनुह्यां दातुमर्हसि भैरवाय महाधर्मोपचारार्थे गन्धाक्षर पुष्पाणि समर्पयामि भोधिपदेव रूपस्त्वं धर्मसाक्षी अभिघ्नकृत्यावत् धर्म समाप्ति स्यात् तावत् त्वं सुस्थिरो भवाधिपस्देवताभ्यो नमः सर्वोपचारार्थे गन्धाक्षर पुष्पाणि समर्पयामि हरि ओं माजौः शान्तिरन्तरिकर्मो शान्तिः शान्तिरापः शान्तिरोगलयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि जतो यतः समीहसे ततो नो अभयं कुरु षण्णः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुदानिर्भवतु श्रीमन्महागणाधिपतये नमः लक्ष्मीनारायणाभ्यां नमः मारी हिरण्यगर्भाभ्यां नमः सती पुरन्दराभ्यां नमः माता पितृचरणकमलेभ्यो नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः देवताभ्यो नमः स्थानदेवताभ्यो नमः वास्तुदेवताभ्यो नमः सर्वेभ्यो देवेभ्यो नमः सर्वेभ्यो ब्राह्मणेभ्यो नमः एतद्धर्मप्रधानदेवताभ्यो नमः श्रीकाशी विश्वेश्वर साम्ब सदाशिवाय नमः श्रीराजाय नमः सुमुखश्चैकदन्तश्च कविलोकजकर्णकः लम्बोदरस्य विघ्नो विघ्ननाशो विनायकः चन्द्रो गजाननाद्वादशैतानि नामानि अपठे शृणुयादपि विद्यारम्भे प्रवेशे निर्गमे तथा सङ्ग्रामे सङ्कटे चैव विघ्नस्तस्मात्